ॐ द्रां दत्तात्रियाय नमः ॐ श्रीदत्तमहामालामन्त्रः ॐ विदं विष्णुर्विचक्रमे त्रिदानिधत्ते पदम् सुमूढमस्य पाग् सुरे स्वाहा त्रीणि पदाविचक्रमे अदाप्यः अतो धर्माणि धारयन् पदविष्णोः पदमं पदघो सदा पश्यन्ति सूरयः दिवीव चक्षुत्राततम् ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तविचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आम् असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं आकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः क्षोभणाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशीकुरु वशी कुरु आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खैं खैं मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणिच्छिन्देच्छिन्दे ग्रहान् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा